पूजयस्व शिवस्वन्तम् भास्करं भुवनेश्वरम् सर्वदेवतात्मको हेश तेजस्वी अस्मि भावनः एष देवासुरगणा लोकान् पाति अवस्थिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनतत्कालो यमः सोमो ह्यवाम्पतिः पितरो वसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्निः प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खगस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिध्वजा सहस्राक्षी सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनशम्भुः सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिरसप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेधी रुक्मधुः सामपारगः धनवृष्टि रपामित्रो विन्ध्यावी विप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये